श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। ఓం నమో వెంకటేశాయ. అఖిలాండకోటి బ్రహ్మాండ నాయకుడైనటువంటి శ్రీ వెంకటేశ్వర స్వామి వారి సన్నిధిలో లోక కళ్యాణార్థం తిరుమల తిరుపతి దేవస్థానం వారు ప్రతినిత్యం అఖండ వేద పారాయణం అనేటువంటి కార్యక్రమాన్ని నిర్వహిస్తూ ఉన్నారు. ఈ కార్యక్రమంలో భాగంగా ఋగ్వేద పారాయణం జరుగుతూ ఉన్నది. ఋగ్వేదములో చెప్పబడిన గాయత్ర్యాది ఛందస్సులలో నాలుగవదైన బృహతీ ఛందస్సు యొక్క స్వరూపము ఈ విధముగా ఉన్నది. 36 అక్షరములుగాను 4 పాదములుగాను ఉన్నది. బృహతీ ఛందస్సు బృహస్పతి దేవత నుంచి ప్రకాశించినట్లు శృతివాక్యములు తెలియజేస్తూ ఉన్నాయి. బృహతీ ఛందస్కుములైన మంత్రములు పఠనం ద్వారా, శ్రవణం ద్వారా, అనుష్ఠానం ద్వారా ధనప్రాప్తి, యశప్రాప్తి కలుగుతాయి అని బృహత్యౌ శ్రీకామో యశస్కామ కుర్వీత ఇత్యాది వాక్యములు తెలియజేస్తూ ఉన్నాయి. ఋగ్వేదములో 427 బృహతీ ఛందస్కములైన మంత్రములు ఉన్నాయి. ఇటువంటి ఛందస్సులతో కూడిన ఈ ఋగ్వేద పారాయణం యావత్ భక్తజనులకు సకల శుభప్రదం కావాలి అని వేదవేద్యుడైన స్వామివారిని ప్రార్థిస్తూ నేటి పారాయణం ప్రారంభిస్తున్నాం. ఓం. अस्य वामस्येति द्विपञ्चाशदृचस्य सूक्तस्य औचथ्यो दीर्घतमाः आद्यानामेकचत्वारिंशदृचाम् विश्वे देवाः तस्याः समुद्रा इत्यस्या वाक्समुद्राक्षरापः शकमयमित्यस्याः शकधूमसोमौ त्रयः केशिन इत्यस्या अग्निसूर्यवायवः चत्वारि वागित्यस्या वाग् इन्द्रम् मित्रमिति द्वयोः सूर्यः 12 प्रधय इत्यस्याः कालचक्रम् यस्त इत्यस्याः सरस्वती यज्ञेनेत्यस्याः साध्याः समानमित्यस्याः सूर्यः दिव्यम् सुवर्णमित्यस्याः सरस्वान् त्रिष्टुप् 12 15 त्रयोविंशी एकोनत्रिंशी षट्त्रिंशी एकचत्वारिंशी च जगत्यः द्विचत्वारिंशी प्रस्तारपङ्क्तिः एकपञ्चाश्यनुष्टुप्। अस्य वामस्य पलितस्य होतुस्तस्य भ्राता मध्यमो अस्त्यश्नाः तृतीयो भ्राता घृतपृष्ठो अस्यात्रा पश्यम् विश्पतिम् सप्तपुत्रम् सप्त युञ्जन्ति रथमेकचक्रमेको अश्वो वहति सप्तनाम त्रिनाभिचक्रमजरामनर्वै यत्रेमा विश्वा भुवनाधीतस्थुः इमं रथमधिये सप्ततस्थुः सप्तचक्रम् सप्त वाहन्त्यश्वाः सप्तस्वसारो अभिसन्नावन्ते यत्र गवान्नीता सप्तनाम कोदादर्श प्रथमम् जायमानमस्थन्वन्तै यदा नस्था बिभर्ति भूम्या असुरसृगात्मा क्वस्मित् को विद्वां समुपागात् प्रष्टुमेतत् पाकः पृच्छामि मनसा बीजानन् देवानामेन निहिता पदानि वत्से बष्कयेधि सप्तदन्तून् विदत्निरे कवय ओतवा अचिकित्वान् चिकिदुषश्चिदत्र कवीन् पृच्छामि विद्मनेन विद्वान् वियस्तस्तम्भशलिमारजांस्यजस्य रूपे किमपि स्विदेकम्। यः प्रावीतु य ईमङ्गवेदास्य वामस्य निहितं पदं वेः। शीर्ष्णः क्षीरम् दुह्रते गावो अस्य वव्रिं वसाना उदकम् पदापूः। माता पितरामृत आवाभाजतीत्यग्रे मनसा संहि जग्मे। सा बीभत्सुर्गर्भारसा निविद्धा नमस्वन्त इदुपवाकमीयुः। युक्ता मातासीद्धुरि दक्षिणाया अतिष्ठद्गर्भो वृजनीष्वन्तः। अमीमेद्वत्सो अनुगामपश्यद्विश्वरूप्यम् त्रिषु योजनेषु। तिस्रो मातृस्त्रीन् पितॄन् बिभ्रदेक ऊर्ध्वस्तस्थौ नेमवग्लापयन्ति। मन्त्रयन्ते दिवो अमुष्य पृष्ठे विश्वमिदं वाचमविश्वमिन्वा। द्वादशारन्नहि तज्जराय वर्वर्ति चक्रम् परित्यामृतस्य। आपुत्रा अग्ने मिथुनासो अत्र 720 तस्थुः। पञ्चापादम् पितरम् द्वादशाकृतिम् दिव आहुः परे अर्धे पुरीषिणम्। अथे मे अन्य उपरे विचक्षणम् सप्तचक्रे शलाल आहुरर्पीतम्। पञ्चारे चक्रे परिवर्तमाने तस्मिन्नातस्थुर्भुवनानि विश्वा। तस्य नाक्षस्तप्यते भूरि भारः सनादेव न शीर्यते सनाभिः। सनेमि चक्रमजरम् विवावृत उत्तानायाम् दशायुक्ता वहन्ति। सूर्यस्य चक्षुरजसैत्यावृतम् तस्मिन्नार्पीता भुवनानि विश्वा। साकञ्जानाम् सप्तथामाहुरेकजम् षळित्यमारुषायो देवजा इति। तेषामिष्टानि विहितानि धामशस्थात्रे रेजन्ते विकृतानि रूपशः। स्त्रियः सतीस्ताम् उमे पुंस आहुः पश्यादक्षण्वान्न विचेतदन्धः। कविर्यः पुत्रः स ईमाचिकेतयस्ताविजानात् स विदुष्पिता सात्। अवः परेण पर एण वत्सं बिभ्रात्। सा कद्रीचीकम् स्विदर्थम् परागात् क्व स्वित्सूते न हि यूथे अन्तः। अवः परेण पितरय्यो अस्यानुवेद पर एनावारेण। कवीयमानः कयः प्रवोचद्देवम् मनः कुतो अधिप्रजातम्। ये अर्वाञ्चस्ताम् उपराच आहुर्ये पराञ्चस्ताम् उ अर्वाच आहुः। सोमतानि धुरानयुक्ता रजासो वहन्ति। द्वासु पर्णा सयुजा सखाय समानं वृक्षं परीशस्वजाते। तयोरन्यः पिप्पालं स्वात्वत्यनष्टन्नन्यो अभिचाकशीति। यत्रा सुपर्णा अमृतस्य भागमनिमेषं विदधाभिस्वरन्ति। इनो विश्वस्य भुवनस्य गोपाः समाधीरः पाकमत्राविवेश। यस्मिन् वृक्षे मध्वरः सुपर्णानि विशन्ते सुवाते चाधिविश्वे। तस्येताहुः पिप्पलम् स्वात्वग्रे तन्नोन्नाशत्यः पितरन्न वेद। यद्गायत्रे अधिगायत्रमाहीतन्त्रैष्टुभात्वात्रैष्टुभन्निरदक्षत यद्वा जगज्जगत्याहीतम् पदैय इत्तद्विदुस्ते अमृतत्वमानशुः। गायत्रेण प्रतिमिमीते अर्कवर्केण सामत्रैष्टुभेन वागम् वागेन वागम् द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः। जगाता सिन्धुम् दिव्यस्तभायत्रथन्तरे सूर्यम् पर्यापश्यत्। गायत्रस्य समिधस्तिस्र आहुस्ततो मह्ना प्ररीरिचे महित्वा। उपह्वये सुदुःखान् धेनुमेताम् सुहस्तो गोधुकुतदो हरेणाम् श्रेष्ठम् वितासा विषन्नोभीद्धो घर्मस्तदृश प्रवोचम्। हिङ्कृण्वती वासुपत्नी वसूनाम् वत्समिच्छन्ति मनसाभ्यागात्। दुहामश्विभ्याम् पयो अज्ञेयम् सावर्धताम् महते सौभागाय। गौरामी मेदनो वत्सम् विशन्तम् मूर्धानम् हिङ्गाकृणोन्मातवाौ। सृक्वानम् घर्ममभिवावसानामिमातिमायुम् पयाते पयोभिः। अयम् सशिङ्क्ते येन गौरभीवृतामिमातिमायुम् ध्वसनावधिश्रिता। सा चित्तिभिर्निः चकारमत्यम् विद्युद्भवन्ति प्रतिभौरिमौहत। अनच्छाये तुरगाद् जीवमेजध्रुवम् मध्यापस्त्यानाम्। जीवो मृतस्य चरति स्वधाभिरमर्त्यो मर्त्येनाशयोनिः। अपश्यम् गोपामणिपद्यमानमा च परा च पथिभिश्चरन्तम्। स सत्रीचीः स विशोचीर्वसान आवारीवर्ति भुवनेष्वन्तः। यीञ्चकारणसो अस्य वेद यीन् ददर्श हिरुगिन्नु तस्मात्। स मातुर्यो न परिवीतो अन्तर्बाह प्रजा निर्रतिमा विवेश। द्यौर्मे पिता जानितानाभिरत्र बन्धुर्मे माता पृथिवी महीयम्। उत्तानयोश्चम्बो ओर्योनिरन्तरत्र पिता दुहितुर्गर्भमादात्। पृच्छामि त्वा परमन्तम् पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः। पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमं व्योम। इयं वेदिः परो अन्तः पृथिव्या अयं यज्ञो भुवनस्य नाभिः। अयं सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाचः परमं व्योम। सप्तार्धा गर्भा भुवनस्य रेतो विष्णोस्तिष्ठन्ति प्रदिशा विधर्मणि। ते धीतिभिर्मनसा ते विपश्चितः परिभुवः परिभवन्ति विश्वतः। न विजानामि यदि वेदमस्मि निन्यः सन्नद्धो मनसा चरामि। यदा मागन् प्रथमजातस्यादिद्वाचो अश्नुवे भागमस्याः। अपान् प्राङेति स्वधया गृभीतो मर्त्यो मर्त्येनाशयोनिः ताशश्वन्ता विशोचीना वियन्तान्या अन्यं चिक्यर्न निचिक्यरन्यम् ऋचो अक्षरे परमे यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचा करिष्यति य इत्तद्विदुस्त इमे समासते सूयवसाद्भगावती हि भूया अतो वयं भगावन्तः स्याम अद्धितृणामध्ये विश्वदानीं पिबा शुद्धमोदकमाचरन्ति गौरीर्मीमाय सलिलानि तक्षत्येकापदी द्विपदी सा चतुष्पदी अष्टापादी नवापदी बभूवुषी सहस्राक्षरा परमे व्योमन् तस्याः समुद्रा अधिविक्षारन्ति तेन जीवन्ति प्रदिशश्चतस्रः ततः क्षरत्यक्षरम् तद्विश्वमुपाधीवति शकमयम् धूममारादापश्यम् विषुवता पर एनावारेण उक्षानम् पृश्नीमपचन्त वीरास्तानि धर्माणि प्रथमान्यासन् त्रयः केशिना ऋतुथा विचक्षते संवत्सरे वापत एका एषाम् विश्वमेको अभिजष्टे शचीभिर्भ्राजिरेकस्य ददृशेन रूपम् चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहिताने गायन्ति तुरीयम् वाचो मानुष्या वदन्ति इन्द्रम् मित्रम् वरुणमग्निमाहुरथो दिव्यः स सुपर्णो गरुत्मान् एकं सद्विप्रा बहुधा वदन्त्यग्नियमं मातरिश्वानमाहुः कृष्णन्नियानं हरायः सुपर्णा अपोपसानादिवमुत्पादन्ति तावावृत्रन् सदानाधृतस्यादिद्घृतेन पृथिवी व्युद्यते द्वादश प्रधयश्चक्रमेकम् त्रीणि नभ्यानिक उदच्चिकेत तस्मिन् साकम् त्रिशतान शङ्कवोऽर्पिता षष्टिर्न चालाचलासाः यस्ते स्तनः यो मायो भूर्येन विश्वा पुष्यासि वार्याणि यो रत्नधावा सुविद्यः सुदत्रः सरस्वति तमिह धातावेकः यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनागम् महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः समानमेतदुदकमुच्चैत्यवचाभिः भूमिम् पर्जन्या जिन्वन्ति दिवम् जिन्वन्त्यग्नयाः दिव्यम् सुपर्णम् वायसम् बृहन्तमपाङ्गर्भम् दर्शतमोषधीनाम् अभिपतो वृष्टिभिस्तर्पयन्तम् सरस्वन्तमवासे जोहवीमि कया शुभेति पञ्चदशर्थस्य सूक्तस्य तृतीयाद्ययवृचाम् एकादशी वर्ज्यानाम् मरुतः त्रयोदश्यादिति सृणामगस्त्यः शिष्टानामिन्द्र ऋषिः सर्वसूक्तस्य मरुत्वानिन्द्रो देवता त्रिष्टुप्छन्दः। कया शुभा सवायसः सनीलाः समान्या मरुतः सम्मिमिक्षुः। कया मती कुत एता स एतेऽर्चन्ति शुष्मं वृषाणो वसूया। कस्य ब्रह्माणि जुजुषर्युवानः को अध्वरे मरुत आवावर्त। श्येनाम् इव ध्वजातो अन्तरिक्षे केन महामनसारीरमाम। कुतस्त्वमिन्द्रमाहीनः सन्नेको यासि सत्पते किन्त इत्था। सम्पृच्छसे समराणः शुभानैर्वोचेस्तन्नो हरिवो यत्ते अस्मे। ब्रह्माणि मे मतयः शंसुतासः शुष्मा इयर्ति प्रभृतो मे अद्रिः। आशासते प्रतिहर्यन्त्युक्थे माहरी वहतस्तानो अच्छा। अतो वयमन्तमेभिर्युजाना स्वक्षत्रेभिस्तन्वा अशुम्भमानाः। महोभिरेताम् उपयुज्महेन्विन्द्रस्वधामनुहिनो बभूथ। क्वा अस्यावो मरुतस्वधासीद्यन्मामेकम् समधत्ता इहत्ये। अहं ह्यो उग्रस्ताविशस्तु विश्वान् विश्वस्य शत्रोरणामं वधस्नैः। भूरि चकर्थयुज्येभिरस्मे सामानेभिर्वृषभपौंस्येभिः। भूरीणि कृणवामाशभिष्ठेन्द्र क्रत्वा मरुतो यद्वशाम। वधीं वृत्रं मारुत इन्द्रियेण स्वेन भामेन तविशोपभूवान्। अहमेतामनवे विश्वश्चन्द्राः सुगा अपश्चाकरवज्रबाहुः। अनुत्तमाते मघवन्न किन्नु नत्वा वाङ् अस्ति देवता विदानः। न जायमानो न शाते न जातो यानि करिष्या गृणिः प्रवृद्धा। एकस्य जिन्मे विभ्वा अस्त्वजो यानुदृश्वान् कृणवै मनीषा। अहं ह्यो उग्रो मारुतो विदानो यानित्यवमिन्द्र इतीश एषाम्। अमन्दन्मा मरुतस्तोमो अत्र यन्मे नरश्रुत्यं ब्रह्मा चक्रा। इन्द्राय वृष्टे सुमाखाय मह्यं सख्ये सखायस्तन्वे तनूभिः। एवेदेते प्रतिमारोचमाना अनेद्यश्रव एषो दधानाः। सञ्चक्ष्या मरुतश्चन्द्रवर्णा अच्छान्तमे छदयाथा च नूनम्। कोऽन्वत्र मरुतो मामहे वः प्रयातन सखीं गच्छा सखायः। मन्मानिचित्रा अपि वातयन्त एषां भूतनवेदामरुतानाम्। आयुद्दुवस्याद्दुवसेन कारुरस्माञ्चक्रे मान्यस्य मेधा। ओषु वर्तमरुतो विप्रवच्छेम ब्रह्माणि जरिता वो अर्चत। एष वस्तोमो मरुत इयङ्गीर्मान्धार्यस्य मान्यस्य कारोः। एषा यासीष्टतन्वे वयां विद्यामेषं वृजनं जीरदानुम्। तन्नुवोचामेति पञ्चदशर्चस्य सूक्तस्य मैत्रावरुणिरगस्त्यः मरुतो जगती अन्त्ये द्वे त्रिष्टुभौ तन्नुवोचामरभसाय जन्मने पूर्वम् महित्वम् वृषभस्य केतवे ऐधेवयामन् मरुतस्तु विश्वनो युधेव शक्रास्तविषाणी कर्तना नित्यन्न सोनम् मधुबिभ्रात उपक्रीडन्ति क्रीडा विदधेषु घृष्वायः नक्षन्ति रुद्रा अवासानमश्विनन्नमर्धन्ति स्वदावसोह विश्रुतम् यस्मा ऊमासो अमृता अरासतरायस्पोषम् च हविषा ददाशुषे उक्षन्त्यस्मै मरुतो हिता इव पुरोरजांसि पयासामयो भुवाः आयेरजांसि तरीषिभिरव्यातप्रभ एवासस्वयातासो अध्वजन् भयन्ते विश्वा भुवनानि हर्म्या चित्रो वो यामः प्रयाताः सृष्टिषु यत्रेषयामानदयन्त पर्वतान् दिवो वा पृष्ठन्नर्या अजुच्यवोः विश्वो वो अज्मन् भयते वनस्पतीरधीयन्तीव प्रजीहित ओषधिः यूयन्नावुग्रामरुतः सुचेतुनारिष्टग्रामाः सुमतिम् पीपर्तना यत्रा बोधिद्युद्रदाधिक्रिनिर्दतीरिणाति पश्वः सुधीदेव बर्हणा प्रस्कम्भलेष्णा अनबभ्रणाधसोलातृणासो विदधेषु सुष्टूताः अर्चन्त्यर्कम् मादिरस्य पीतये विदुर्वीरस्य प्रथमानि पौंस्या शरभोजिभिस्तमविहृते रघात् पूर्भिरक्षतामरुतो यमावाथ जनय्यमग्रास्तवसो विरप्शिनः पाथनाशंसात्तनायस्य पुष्टिषु विश्वानि भद्रामारुतो रथेषु वो मिथस्पृध्येव तविषान्याहीता अंसेष्वावः प्रपाथेषु खादयोक्षो वश्चक्रा समया विवावृते भूरीणि भद्रानर्येषु बाहुषु वक्षस्सु रुक्मारभसासो अञ्जयाः अंसेष्वेताः पविषुक्षुरा अधिवयो न भक्षान् व्यनुश्रियोधिरे महान्तो मह्ना विभो वो विभूतयो दूरे दृशो ये दिव्या इव स्त्रुभिः मन्द्रासु जिह्वास्वरीतार आसभिः सम्मिश्ला इन्द्रे मरुतः परिष्टुभाः तद्वः सुजाता मरुतो महित्वनम् दीर्घम् वो गात्रमदीतेरिव व्रतम् इन्द्रश्च नत्यजासा विहृणाति तज्जनाय यस्मै सुकृते अराध्वम् तद्वो जामित्वम् मारुतः परे युगे पुरो यच्छंसाममृता स आवत अयाधियामनवे सृष्टिमाव्यासागन्नरो दंसनैराचिकित्रिरे येन दीर्घम् मारुतः शोषवामयुष्माकेन परीण साधुरासः। आयत्तदनन् वृजने जनास एभिर्यज्ञेभिस्तदभीष्टिमस्याम्। एष वस्तोमो मरुत इयङ्गीर्मान्धार्यस्य मान्यस्य कारोः। एषायासीष्टतन्वे वयाम् विद्यामेषम् वृजनम् धीरदानम्। सहस्रन्त इत्येकादशर्चस्य सूक्तस्य मैत्रावरुणिरगस्त्यः मरुत आद्याया इन्द्रस्त्रिष्टुप्। सहस्रन्त इन्द्रोदयो नः सहस्रमिषो हरिवो गोत्ततमाः। सहस्रं रायो मादयध्यै सहस्रिण उपानो यन्तु वाजाः। आनोभिर्मरुतो यान्त्वच्छाज्येष्ठेभिर्वा बृहद्दिवैः सुमायाः। अधयदेशान् नियुतः परमाः समुद्रस्य चिद्धनयन्त पारे। मिम्यक्षयेषु सुधीता घृताची हिरण्यनिर्निगुपारानरुष्टिः। गुहाचरन्ति मनुषो नयोषा सभावाति विदध्येव संवाक्। पराशुभ्रा अयासो यव्यासाधारण्येव मरुतो मिमिक्षुः। नरोदसी अपानुदन्त घोरा जुषन्त वृधम् सख्याय देवाः। जोषद्यदीमसूर्या सजध्यै विषीतस्तु कारोदसी रमणाः। आसूर्येव विदतो रथम् गात्वेष प्रतीकानभसो नेत्या। आस्थापयन्त युवती युवानः शुभे निमिष्लाम् विदथेषु भद्राम्। अर्को यत्त्वो मरुतो हविष्मान् गायद्गाथम् सुतसोमो दुभस्यन्। प्रतम् विवक्मि वक्म्यो य एषाम् मरुताम् महिमा सत्यो अस्ति। स च यदीम् वृषमणा अहय्यस्थिरा चिज्जनीर्वहते सुभागाः। पान्ति मित्रावरुणावपद्याच्च यात ईमर्यमो अप्राशस्तान्। उदच्यावन्ते अच्युता ध्रुवाणी वा वृध ईम् मरुतो दातीवारः। नहि नुवो मरुतो अन्त्यस्मे आरात्ता चिच्छवासो अन्तमापुः। ते धृष्णुनाशवासा शूशुवांसोर्नो न द्वेषो धृषता परिष्ठुः। वयमत्येन्द्रस्य प्रेष्ठा वयं श्वो वोचेमहि सपर्ये। वयं पुरामहि जनो अनुद्योन्तन्नर्भुक्षा नरामनुष्यात्। एष वस्तोमो मरुत इयङ्गीर्मान्धार्यस्य मान्यस्य कारोः। एषायासीष्टतन्वे वयाम् विद्यामेषम् वृजनम् जीरदानम्। यज्ञायज्ञे निदधर्चस्य सूक्तस्य मैत्रावरुणिरगस्त्यः मरुतो जगती अन्त्यास्तिस्रस्त्रिष्टुभः। यज्ञायज्ञावः समनादो दुर्वनिर्धियम् धियम् वो देवया ऊदरिध्वे। आवोर्वाचः सुविताय रोदस्योर्महे वावृत्यामवासे सुवृत्तिभिः। वव्रासो न ये स्वजा स्वदावस इषं स्वादभिजायन्त धूतायः सहस्रियासो अपान्नोर्मय आसागावो वन्द्यासो नोक्षणाः सोमासो न ये सुतासृप्तां शावो हृत्सु पीतासो दुवसो नासाते ऐषामंशेषु रम्भिणी वरालभे हस्तेषु खादिश्च कृतिश्च सन्दधे अवस्वयुक्ता इव आवृथा ययुरमर्त्याः कषाया चोदधत्मना अरेण वस्तु विजाता आचच्यवर्दृढानि चिन्मरुतो भ्राजादृष्टयः को वान्तर्मारुतऋष्टिविद्युतो रेजातित्मना हन्वेव जिह्वया धन्वच्युता ईशान्ययामानि पुरुप्रैषा अहन्यो ओ नैताशः क्व स्विदस्य रजसो महस्परं क्वावारं मरुतो यस्मिन्नायया यच्चावयाथ विथुरेव संहितं यद्रीणापदधत्वेषमर्णवम् सातिर्नवो मावती स्वर्वती त्वेषा विपाकामरुतः पिपिष्वती भद्रावो रातिः प्रोणतो न दक्षिणा पृथुज्रयी असुर्ये भजञ्जाति प्रदिष्टो भन्ति सिन्धवः पविभ्यो यदभ्रियां वाचामुदीरयन्ति अवस्मयन्त विद्युतः पृथिव्यां यदीघृतं मरुतः पृष्णुवन्ति असूतपृष्टिर्महतेरणाय त्वेषमयासां मरुतामनीकम् ते सप्सरासो जनयन्ताभ्वमादित्स्वधामि शिरां पर्यापश्यन् एष वस्तोमो मरुत इयङ्गीर्मान्धार्यस्य मान्यस्य कारोः एषायासीष्टतन्वे वयां विद्यामेषं व्रजनं चीरदानुम् महश्चिदित्यश्चर्चस्य सूक्तस्य मैत्रावरुणिरगस्त्यः इन्द्रस्त्रिष्टुप् द्वितीया विराट् महश्चित्त्वमिन्द्र यत एतान् महश्चिदसित्यजासो मरुता समो वेधो मरुतान् चिकित्वान् सुम्नावानुष्वतवहि प्रेष्ठा अयुज्रन्त इन्द्र विश्वकृष्टिर्विधानासो निःशिभो मत्यत्र मरुतां पृत्सुतिर्हासमाना स्वर्मेघस्य प्रधनस्य सातौ अम्यक्साता इन्द्रवृष्टिरस्मे सनेम्यभ्वं मरुतो जुनन्ति अग्निश्चिद्धिष्मादशेषु शुक्वानापो न द्वीपं दधाति प्रयांसि त्वन्तो न इन्द्रतं रयिन्दा ओजिष्ठया दक्षिणयेव रातिम् स्तुतश्च यास्ते चकरन्त वायोस्तनन्न मध्वः पीपयन्त वाजैः त्वे राया इन्द्रदोषतामाः प्रणेतारः कस्याचिदृतायोः तेषु नो मरुतो मृडयन्तु ये स्मा पुरागातूयन्तीव देवाः प्रतिप्रयाहीन्द्रमीढुषो नृन्महः पार्थिवे सदा नेयतस्व। अधयदेषां पृथुबुध्नास एतास्तीर्थेनार्यः पौंस्यानि तस्थुः प्रतिघोराणामेतानामयासां मरुतां शृण्व आयतामुपब्दिः ये मत्यम् पृतनायन्तमूमैर्नामानन्न पतयन्त सर्गैः त्वं मानेभ्य इन्द्र विश्वजन्यारदामरुद्भिः शुरितो गोअग्राः स्तवानेभिस्तवसे देवदेवैर्विद्यामेषम् वृजनम् धीरदानुम् शान्ता पृथिवी शिवमन्तरिक्षन्त्योर्नो देव्यभायन्नो अस्तु शिवादिशः प्रतिशा उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ॐ।